श्रीगणेशस्तवः। ऋषिरुवाच। अजन्निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम गणेशं भजेम श्रीगणेशं भजेम। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम गणेशं भजेम श्रीगणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम गणेशं भजेम श्रीगणेशं भजेम। रजो योगतो ब्रह्मरूपं श्रुतिज्ञं सदा कार्यसक्तं हृदा चिन्त्यरूपं जगत्कारणं सर्वविद्यानिदानं परब्रह्मरूपं गणेशं नतास्मः गणेशं नतास्मो गणेशं नतास्मः। सदा सत्ययोग्यं मुदा क्रीडमानं सुरारीन् हरन्तं जगत्पालयन्तं अनेकावतारं निजज्ञानहारं सदा विश्वरूपं गणेशं नमामः गणेशं नमामः गणेशं नमामः। तमोयोगिनं रुद्ररूपं त्रिनेत्रं जगद्धारकं तारकं ज्ञानहेतुं अनेकागमैः स्वं बोधयन्तं सदा सर्वरूपं गणेशं नमामः गणेशं नमामः गणेशं नमामः। नमस्तो महारं जनाज्ञानहारं त्रयीवेदसारं परब्रह्मसारं मुनिज्ञानकारं विदूरे विकारं सदा ब्रह्मरूपं गणेशं नमामः गणेशं नमामः गणेशं नमामः। निजैरोषधीस्तर्पयन्तं कराद्यै सुरौघान् कलाभिः सुधास्राविणीभिः दिनेशांशु सन्ताप हारं द्विजेशं शशाङ्कस्वरूपं गणेशं नमामः गणेशं नमामः गणेशं नमामः। प्रकाशस्वरूपं नमो वायुरूपं विकारादिहेतुं कलाभारभूतम् अनेकक्रियानेकशक्तिस्वरूपं सदा शक्तिरूपं गणेशं नमामः गणेशं नमामः गणेशं नमामः। महत्तत्त्वरूपं धराचारिरूपं दिगीशादिरूपम् असत्सत्स्वरूपं जगद्धेतुरूपं सदा विश्वरूपं गणेशं नतास्मः गणेशं नतास्मः गणेशं नतास्मः। त्वदीये मनस्थापयेदङ्घ्रियुगमे जनो विघ्न संघात पीडान् लभेत लसत्सूर्यबिम्बे विशाले स्थितोऽयं जनोध्वान्त पीडां कथं वा लभेत कथं वा लभेत कथं वा लभेत। वयं भ्रामिताः सर्वथा ज्ञानयोगात् अलब्धास्तवाङ्घ्रिं बहून् वर्षपूगान् इदानीमवाप्तास्तवैव प्रसादात् प्रपन्नान् सदा पाहि विश्वं भराद्य विश्वं भराद्य विश्वं भराद्य। एवं स्तुतो गणेशस्तु सन्तुष्टो भून्महामुने कृपया परयोपेतो भिधातुमुपचक्रमे। इति श्रीऋषिकृतो गणपतिस्तवः सम्पूर्णः।